श्रीगणेशाय नमः। श्रीसद्गुरवे नमः। कराभ्यां परशुञ्चापम् दधानं रेणुकात्मजम् जामदग्न्यं भजे रामम् भार्गवं क्षत्रियान्तकम्। नमामि भार्गवं रामम् रेणुकाचित्तनन्दनम् मोचिताम्बार्तिमुत्पात नाशनं क्षत्रनाशनम्। भयार्तस्वजनत्राण तत्परं धर्मतत्परम् गतवर्गप्रियं शूरम् जमदग्निसुतं मतम्। वशीकृतमहादेवम् तृप्तभूपकुलान्तकम् तेजस्विनं कार्तवीर्य नाशनं भवनाशनम्। परशुं दक्षिणे हस्ते वामे च दधतं धनुः रम्यं भृगुकुलोत्तंसम् घनश्यामं मनोहरम्। शुद्धं बुद्धं महाप्रज्ञा मण्डितं रणपण्डितम् रामं श्रीदत्तकरुणा भाजनं विप्ररञ्जनम्। मार्गेणाशोषिताब्ध्यंशम् पावनं चिरजीवनम् य एतानि जपेद राम नामानि सकृती भवेत्। इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीमद्वासुदेवानन्द सरस्वती विरचितं श्रीपरशुरामस्तोत्रं सम्पूर्णम्।